आदिभूताय भूभृते अनेक रूप रूपाय विष्णवे प्रभविष्णवे सशंख चक्रं सकीरकुण्डलं सपीतवस्त्रायां पारिजातस्यां हेम सिंहासनोपरि आसीनं मङ्गलम् विश्वस्मै नमः। हरिः ओम्। विश्वं विष्णुर्वचत्कारो भूतभव्यवक्त्रभूः भूतकृद्भूतभूतभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो क्षर एव च योगो योगविदां नेता प्रधानः पुरुषेश्वरः नरसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शिवः सानुभूतादिनिरव्ययः सम्भवो भावनो भक्तः प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्पष्ट सवित्रस्तविरो ध्रुवः अग्रायं कृष्णो लोहिताक्ष प्रदर्दनः प्रबोधस्त्रिकूटामा पवित्रं मङ्गलं परम् ईशानं प्राणदः प्राणो ज्येष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञा कृतिरात्मवान् सुरेशं शरणं शर्मा विश्ववेदा प्रजाभवः अहं संवत्सरो व्याला प्रत्यय सर्वदर्शनः अज सर्वेश्वर सिद्ध सिद्धि सर्वाधिरच्युतः वृषागविलयेयात्मा सर्वयोगा विनिस्मृतः वसुर्वसुमनादस्य समात्मा संविता समः अमोघ पुण्डरीकाक्षो महातपः सर्वगा सर्वविद्वानो विश्वसेनो जनार्दनः